श्रीकृष्णाय परब्रह्मणे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गजाननं चन्द्रसमानवर्णं स्वदन्तपाशाङ्कुशलड्डुकानि हस्तैर्दधानं कमलासनस्थं विघ्नेश्वरं नौमि सदा प्रसन्नम्। सुरासुरासेवितपादपङ्कजाकरैर्विराजत्कमनीयपुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा। धामानि व्याघ्रपुर्यां प्रकटितनिजभूमानि नित्यं प्रपुष्यत् गङ्गासङ्गत्वराणि क्षितिधरसुतया साधुसङ्गत्वराणि। एतानि स्फीतफालेक्षणदहनशिखा गाढलीढस्मराणि व्यामूढैरस्मराणि प्रणतजनतमोघस्मराणि स्मराणि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाढ्यं वाक्पटुत्वं च हनूमत्स्मरणाद्भवेत्।